గోవింద तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वये श्रियं चन्द्रां प्रभासां यशसाज्ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुगन्तु मायान्तरायाश्च वाक्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिस्तमनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे शुद्धिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमुद्धिं च सर्वाण्यर्नुद मे गृहात् गन्धद्वारां मनसकाममाभूतिं वाचः सत्यमशीमहि पशूनागं रूपमह्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्सजन्तु स्निग्धानि तिक्मीतव समे गृहे च देवीं मातरकं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां पुष्करिणीं पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आत्मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यामिरण्यं प्रमोदं कामोदास्योत्साहः इन्द्रियं पुरुषानहं पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मनारायणे विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्म